स्वागतमस्ति तत्र भवतां सर्वेषां ईपीजी पाठशालायाम्। अहं डॉक्टर सुधांशुभूषण पंडा अत्र श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे धर्मशास्त्र विभागे सहाचार्य रूपेण कार्यरतो अस्मि। अत्र अद्य अस्माकं पाठः भवति धार्मिक परंपरा ज्ञानञ्च। अस्मिन्नेव क्रमे धार्मिक परंपरायां गणपति कल्पः, धार्मिक परंपरायां ग्रह शांतिश्च बिंदुद्वयं मुररीकृत्य अस्माकं पाठः प्रवर्तिष्यते। तत्र विषयस्यास्य विषयसूची एतादृशः भवति। आदौ तावत् प्रस्तावना क्रियते, ततः परं धर्म परंपरायां गणपति कल्पः, गणपतेः विघ्ननाशकत्वं, विघ्नस्य कारक हेतुः, विघ्नानां के सन्ति ज्ञापक हेतवः त एवापि विचार्यन्ते। ततः परं विघ्नानां कानि सन्ति प्रत्यक्ष लिंगानि, विघ्न शान्त्यर्थं किं किं कर्म विधानं वर्तते तदेव अत्र विचार्यते। ततः परं स्नपन विधिः, विनायक पूजोपस्थान मंत्राश्च। ततः परं विनायक स्नपनस्य उपसंहारेण किं तावत् संयोगान्तरम् अस्ति तद् विचार्यते। ततः परं ग्रह शान्तिः आलोच्यते। आदौ तावत् ग्रह शान्तेः किं कारणम् अस्ति, तत्र ग्रहाणां नामानि, सूर्यादीनां ग्रहाणां मूर्तिनिर्णयः ततः परं क्रियते। अनन्तरञ्च ग्रहाणां पूजा विधिः निर्णीयते। अनन्तरं ग्रहशान्तये ब्राह्मण भोजनानि, ग्रहाणां शांति निमित्तं ब्राह्मणेभ्यः कीदृशी दक्षिणा दातव्या भवति सापि अत्र विचार्यते। ततः परं शान्तिकामस्य जनस्य कृते विशेष पूजा का कर्तव्या भवति तद्विचार्य ग्रहाधीनः नरेन्द्रः इत्यपि विषये आलोच्यते। अनन्तरम् अस्माभिः विषय संग्रहः क्रियते। तत्र आदौ एवम् उच्यते यत् जातानां लोकानां ब्राह्मण क्षत्रिय वैश्य शूद्राणां जीविकायै कर्माणि धर्म परंपरायां निर्दिष्टानि सन्ति। श्रीमद् भगवत गीतायामपि कुरु कर्म एव तस्मात् त्वं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः इति कर्म प्रशंसापरकाणि वचनानि श्रूयन्ते। मनुस्मृतौ श्रुतिस्मृत्युदितानां कर्मणाम् अनुष्ठानं कर्तव्यम् इति विचारः सुविन्यस्तो वर्तते। उक्तञ्च तत्र भगवता मनुना यत् श्रुति स्मृत्युदितं धर्म मनुतिष्ठन् हिमानवः इह कीर्तिम् अवाप्नोति प्रत्यचानुत्तमं सुखम् इति। अर्थात परमार्थ सिद्धये परमपद प्राप्तये च कर्मणः आवश्यकता वर्तते। कर्मणां तेषाम् अनुभूतानां दृष्टादृष्ट फलसाधनानां स्वरूपाणि धर्म परंपरायां विचारितानि सन्ति। समेषां तेषां कर्मणां फलसाधनन्तु अविघ्नम् अस्तु इति धिया विघ्नहर्तुः गणपतेः पूजा क्रियते। तत्र तस्य पूजा कथं क्रियते, कथंच तस्य फलम् अवाप्यते इति विषये विचारः सम्प्रति संप्रवर्तते। विघ्नस्य कारक हेतुः पुरुषार्थ साधन भूतानां कर्मणां अनुष्ठान समये उपजायन्ते यानि विघ्नानि तेषां निराकरणं विना सिद्धिलाभः नैव संभवति। तस्मात् भगवता याज्ञवल्क्येन पुष्पदंत प्रभृति गणानां अधिपति रूपेण भगवान् विनायकः शिव ब्रह्माभ्यां नियुक्त इति कथितः। वस्तुतः विनायकः कर्मणः विघ्न विनाशक निमित्त परक एव बुध्यते। अनेन
विघ्नस्य शान्ति अनेन विघ्नस्य यानि कारणानि तेषां समेषामेव कारणानां विनाशम् आपादयति। अनेन विघ्नस्य यानि कारणानि तेषां समेषामेव कारणानां विनाशम् आपादयति विनायकः। अनेन खलु उभयविध विघ्न हेतुः परिज्ञानं भवति। पुनश्च विघ्नस्य प्राग्भावः प्रध्वंसाभावश्च अस्मात् बोध्यते। अत्र उदाहरणं दीयते यत् रोगस्य प्राग्भावं प्रध्वंसाभावं च यदि नैव ज्ञायते तर्हि न कोऽपि चिकित्सकः समीचीनां चिकित्सां कर्तुं शक्नोति। तथैव उभयोः प्राप्ति अनेन भगवता विनायकेन भवति। स्वयमेव विघ्नस्य कारक हेतुः। यथोच्यते अत्र स्मृतिकारेण याज्ञवल्क्येन यत् विनायकः कर्मसिद्ध्यर्थं विनियोजितः गणानाम् अधिपत्ये च रुद्रेण ब्रह्मणा तथा। विघ्नस्य ज्ञापक हेतुः। विघ्नस्य सम्यक् निवारण निमित्तं यथा अस्माभिः कारक हेतवः ज्ञाताः तथैव विघ्नस्य ज्ञापक हेतवोऽपि ज्ञातव्याः भवन्ति। वस्तुतः एत अपि ज्ञापक हेतवः विघ्नस्य एव कृते उद्दिष्टाः सन्ति। तत्र हेतवः उच्यन्ते भगवता याज्ञवल्क्येन यत् तेनोपसृष्टो यस्तस्य लक्षणानि निबोधत स्वप्ने अवगाहते अत्यर्थ जलम मुंडांश्च पश्यति कासाय वाससश्चैव क्रव्यादाश्चाधिरोहति अन्त्यजैर्गर्धभैरुष्ट्रैः सहैकत्रावतिष्ठते व्रजन्नपि तथात्मानं मन्यते अनुगतं परैः इति। अर्थात यह खलु विनायकेनाभिभूतो भवति तस्य लक्षणानि स्वप्ने दृश्यन्ते। यह पुनः एवं भूतलक्षणानि यथा अतिजले निमज्जनं स्रोतसी प्रवहनं मुंडितं लोकं कासाय वासपरिहितं लोकं क्रव्याद पशुपक्षिणः चंडाल खर उष्ट्र प्रभृतीनि च पश्यति स खलु विघ्नेन प्रपीडित इति ज्ञायते। अपि च स्वप्ने यदि कश्चित् गमनकाले आत्मानम् अपरैः अनुगतम् इति पश्यति मनसि वा कदाचित् सुखं नानुभवति सः वस्तुतः गणपतिना अभिभूतः विघ्नेन च प्रपीडितः इति धर्म परंपरायां वचांसि विद्यन्ते। तत्र विघ्नानां प्रत्यक्षलिंगानि गणपत्यभिभूतस्य विघ्न प्रपीडितस्य च कानि प्रत्यक्षलिंगानि इति विषये यद्यपि शास्त्रेषु विचाराः प्राप्यन्ते तथापि भगवता याज्ञवल्क्येन यादृशः विचारः उपपादितः सोऽत्र सर्वान् अतिरिच्यते। तेनोक्तं यत् विमना विफलारम्भः संसिदत्यनिमित्ततः तेनोपसृष्टो लभते न राज्यं राजनन्दनः कुमारी च न भर्तारम् अपत्यं गर्भमङ्गना आचार्यत्वं श्रोत्रियश्च न शिष्यो अध्ययनं तथा वणिग्लाभं न चाप्नोति कृषिं चापि कृषिवलः इति। तत्र कार्यं यदि सर्वं निष्फलं भवति असमाप्तं च तिष्ठति विना कारणं यदि व्यक्तिः दुःखम् अनुभवति तर्हि नूनमेव अत्र ज्ञायते यत् एतानि खलु विघ्नानां प्रत्यक्षलिंगानि। पुनश्च विनायके प्रतिकूले राजपुत्रोऽपि राज्यं न लभते कुमारी उत्तमं वरं न प्राप्नोति न नारी गर्भं धत्ते
नापि संतानं लभते। अनेनैव प्रकारेण यदि श्रोत्रियः वेदज्ञो भूत्वापि आचार्यपदं नालंकरोति नापि शिष्याः तस्मादधीतुम् आगच्छन्ति। शिष्याः वा यदि अध्ययनात् वञ्चिताः भवन्ति तर्हि एतत् सर्वम् अपि विघ्नस्य प्रत्यक्षलिङ्गत्वेन परिगण्यते। अपि च एतत् सर्वम् अपि विघ्नस्य प्रत्यक्षलिङ्गत्वेन परिगण्यते। अपि च यदि वणिक् व्यवसायात् लाभं सम्यक् नैव प्राप्नोति तर्हि एतत् सर्वम् अपि विघ्नस्य प्रत्यक्षलिङ्गम् इति ज्ञायते। विघ्नशान्त्यर्थं कानि कानि कर्माणि कर्तव्यानि इति विषये विघ्नशान्त्यर्थं कानि कानि कर्माणि कर्तव्यानि इति विषये सम्प्रति कर्मविधानानि आलोच्यन्ते। वस्तुतः यद्यपि अनेकानि विघ्नानि शास्त्रनिर्दिष्टानि दृश्यन्ते तथापि तेषां शान्तये कर्माणि अपि विधातव्यानि भवन्ति। अतः कर्माणि विघ्नानुकूलानि लोकविध्यनुसाराणि च भवितव्यानि। आदावेव तत्र आज्येन सह गौरसर्षपकलकं मेलयित्वा शरीरे मर्दनं कार्यम्। ततः परं विघ्नप्रपीडितं जनं स्नापयेत्। स्नापनविधिश्च तत्रैव धर्मशास्त्रपरम्परायां सम्यग् उच्यते। स्नापनविधिः विनायकपूजोपस्थापनमन्त्राश्च तत्र सर्वौषधिं सर्वगन्धं च विघ्नप्रपीडितस्य मस्तके लेपयित्वा भद्रासने तम् उपवेश्य श्रुताध्ययनसम्पन्नैः ब्राह्मणैः स्वस्तिं वाचयेत्। अत्र स्वस्तिवाचनम् अस्य स्वस्तिः भवन्तु ब्रुवन्तु इत्यनेन मन्त्रेण कर्तव्यम्। स्वगृह्यसूत्रविधानेनापि पुण्यः वाचनं कर्तव्यम् इति धर्मपरम्परायां विधानं वर्तते। तत्र उपर्युक्तोदक गन्धादिसहितानि आम्रादिपल्लवशोभितानि स्रग्दामवेष्टितकण्टकानि चन्दनचर्चितानि नवाहत वस्त्रविभूषितानि कृत्वा चतस्रुषु पूर्वादिदिक्षु स्थापयित्वा शुचौ सुलिप्ते स्तण्डिले रचितपञ्चवर्णस्वस्तिके लोहितम् आनडुहं चर्मोत्तरलोमप्राचीनग्रीवम् आस्तीर्य तस्योपरि श्वेतवस्त्रप्रच्छादितम् आसनं कुर्यात्। इदमेव भद्रासनं भवति। अतः परम् अश्वस्थानात् बल्मीकात् संगमाच्च मृत्तिकामानीय अष्टगन्ध गुग्गुल प्रभृत्यैक वर्ण विशिष्टैः चतुर्भिः कलशैः ह्रदादिभ्यो आनीतेन जलेन निक्षिप्य रक्तानडूहस्य चर्मणि यजमानम् उपवेशयेत्। ततः स्वस्तिवाचनानन्तरं पति पुत्रवतीभिः रूपगुणशालिभिश्च स्त्रीभिः पूर्वस्यां दिशि मंगलविधानेन सह स्थापयित्वा कलशानां स्थापनं सहस्राक्ष इति मन्त्रेण आचार्यैः कारयेत्। ततः मन्त्रस्यायम् अर्थः यत् अनेकाभिः शक्तिभिः नैकधाराविशिष्टं यज्जलं ऋषिभिः पवित्रीकृतं तेन जलेन अहं त्वाम् अभिषिञ्चामि। तदपि जलं त्वां पवित्रयतु। अपि च दक्षिणस्यां दिशि स्थापितस्य कलशस्य जलेन भगन्ते वरुणो इति मन्त्रेण अभिषेचनं भवति। स चायं मन्त्रः एवं भवति यत् भगन्ते वरुणो राजा भगं सूर्यो बृहस्पतिः भगं इंद्रश्च वायुश्च भगं सप्तर्षयो ददु इति। अर्थात राजा वरुणः, सूर्यः,
बृहस्पतिः इंद्रः वायुः सप्तर्षयश्च तव कल्याणं विधास्यन्तु तैः प्रदत्तं कल्याणं त्वं प्राप्नोतु इति। ततः परं तृतीयकलशस्तेन जलेन यत्ते केशेषु इति अनेन मन्त्रेण अभिषेचयेत्। अस्यार्थः यथा तव केशेषु ते मस्तके ललाटे अक्ष्णोश्च यत्तु किमपि अकल्याणम् अस्ति तत्सर्वं जलदेवता हनन्तु। ततः परं चतुर्थकलशस्तेन जलेन पूर्वोक्तैः त्रिभिः मन्त्रैः अभिषेचयेत्। एवं स्नातव्यक्तेः मस्तकोपरि वामहस्ते कुशं संस्थाप्य उदुम्बरवृक्षोद्भवेन श्रुवेण आचार्यः जुहुयात्। ततश्च समीत शाल कटंकट इत्यादिभिः राजपुत्राणां कृते अन्ते स्वाहाकारं योजयित्वा हवनं कुर्यात्। अर्थात् ओम मित्राय स्वाहा, ओम राजपुत्राय स्वाहा इत्यादि मंत्रेण एव। ततः विनायकं प्रणमेत्। तत्र च मंत्रो भवति यत् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् इति। पुनश्च मातरम् अंबिकामपि तत्र प्रणमेत्। मंत्रश्च शुभगाय विद्महे काममालिन्यै च धीमहि तन्नो गौरी प्रचोदयात् इति। ततः परं पूर्वोक्तैः षड्भिः मंत्रैः अग्नौ हवनं कुर्यात्। अनन्तरं च तस्मिन्नेव मंत्रे अग्नि इंद्र प्रभृति दशदिक्पालानां नामानि संयोज्य इंद्राय नमः, अग्नये नमः इत्यादि रूपेण बलिं दद्यात्। अवशिष्टं च अन्नं कूशैः आच्छाद्य शूर्पे संस्थाप्य चतुष्पथे विसर्जयेत्। बलिमन्त्राश्च एवं भवन्ति यत् बलिं गृह्णन्तु इमे देवा आदित्या वसवस्तथा मरुतश्चाश्विनौ रुद्रः सुपर्णः पन्नगाः ग्रहः असुरा यातुधानाश्च पिशाचोरगमातरः शाकिन्यो यक्षवेताला योगिन्यः पुतनः शिवः जृम्भकः सिद्धगन्धर्वः माया विद्याधरः नरः दिक्पालः लोकपालाश्च ये च विघ्न विनायकः जगतां शान्तिकर्तारो ब्रह्माद्याश्च महर्षयः मा विघ्नो मा च मे पापं, मा विघ्नो मा च मे पापं मा सन्तु परिपन्थिनः सौम्या भवन्तु तृप्ताश्च भूतप्रेता सुखावहः इति। ततः परं कृताकृतस्तण्डुल पललोदन पक्वापक्व मत्स्य तथैव मांस पुष्प चित्र चंदनादि सुगंधित द्रव्य गौड़ी माध्वी पिष्टियादि त्रिविधासुरा। ततः परं कृताकृतस्तण्डुल पललोदन पक्वापक्वमत्स्य तथैव मांस पुष्प चित्र चंदनादि सुगंधित द्रव्य गौड़ी माध्वी पैष्ट्यादि त्रिविधासुराः कंदादि मूल पुरीका अपूप उंडेरकस्रक दध्यन्न पायस गूढ़ मिष्टान्न लडुक प्रभृतीनि च द्रव्याणि नीत्वा भूमौ कृत्वा विनायक मातरम् अंबिकां प्रणमेत्। प्रणामात् प्राक् दुर्वा सर्षप पुष्पार्घ्यैः साकं पूर्णं मंजलिं दद्यात्। तत्रोपस्थान मंत्रः एवं भवेत् यत् रूपं देहि जयं देहि यशो देहि भगं भवति देहि मे त्रान् देहि धनं देहि यशो देहि सर्वकामांश्च देहि मे। अर्थात हे देवी मह्यं रूपं देहि यशो देहि ऐश्वर्यं देहि पुत्रं देहि धनं देहि सर्वकामांश्च मे पूरय इति। अनन्तरं
शुक्लांबरधरो भूत्वा शुक्लमाल्यं च धारयित्वा शुक्लचन्दनैः आत्मानं मनुलेप्य ब्राह्मणान् भोजयित्वा ब्राह्मणेभ्यः गुरुभ्यश्च वस्त्रयुग्मं दद्यात्। विनायकस्नापनस्य उपसंहारेण संयोगान्तरम् एवमेव प्रकारेण विनायकस्य ब्राह्मणानां च पूजया पूजकः कर्मफलम् उत्तमांश्च समृद्धिं लभते। प्रत्यहं सूर्यस्य रक्तचन्दन रक्तपुष्प कुङ्कुमादिद्वारा पूजनेन कार्तिकेयस्य गणपतेश्च पूजया सर्वसिद्धिः भवति। एतासां देवानां कृते एतासु एकस्य कृते वा सुवर्णेन रौप्येण वा निर्मितं मूर्तिम् अर्पयित्वा तिलकप्रदानेन च अभीष्टं सर्वं सिद्ध्यति इति धर्मपरम्परायां वचांसि विद्यन्ते। अतः परम् अस्माभिः ग्रहशान्तेः कारणानि विविच्यन्ते। तत्र ग्रहाधीनः जगत् सर्वं ग्रहाधीनाश्च मानवाः इतीदं वचनं सर्वसिद्धं वर्तते। जगत्यस्मिन् वर्तमानानां जीवसकलानां कृते ग्रहाः सुखं प्रापयन्ति दुःखं वा प्रापयन्ति। सुस्थितौ स्थितानां ग्रहाणां प्रभावेण यथा सुखं तथैव दुःस्थितौ स्थितानां ग्रहाणां प्रभावेण दुःखम् एवानुभवन्ति लोकाः। अतः सुखदुःखयोः कारणभूताः ग्रहाः भवन्ति इति धर्मपरम्परायां सिद्धान्तो वर्तते। यद्यपि मनुष्यः कर्मणा सुखं प्राप्नोति दुःखं वा वाप्नोति तथापि ग्रहाणां प्रभावेणापि कर्माणि प्रभावितानि भवन्ति। अतः सुखस्य दुःखस्य च नियामकाः ग्रहाः न केवलं मानवान् अपि च जीवसकलान् प्रभावयन्ति। अतः तएव सुखदुःखस्य हेतवः कारणभूताः वा निश्चप्रचं वक्तुं शक्नुमः। अतः सुखप्रेप्सवो मानवाः ग्रहाणां तेषां शान्तये विविधानि अपि कर्माणि अनुतिष्ठन्ति। तस्मात् ग्रहशान्तिः विचार्यो भवति। कथं ग्रहशान्तिः कर्तव्यः इति जिज्ञासायां ग्रहशान्तिः फलान्तराणि विविच्यन्ते। तत्र ग्रहशान्तेः फलान्तराणि स्मृतिकारः श्री याज्ञवल्क्यः कथयति यत् श्रीकामः शान्तिकामो वा ग्रहयज्ञं समाचरेत् वृष्ट्यायुः पुष्टिकामो वा तथैवाभिचरन्नपि इति। अर्थात समृद्धिम् इच्छता विपदः उपशमनार्थं वृष्टिलाभाय दीर्घजीवनाय पुष्टिकामेन च लोकेन अदृष्टोपायेन आभिचारिकेन कर्मणा शत्रुपीडामिच्छता च ग्रहयज्ञः करणीयाः। ग्रहाणां नामानि तत्र नवग्रहाः सन्ति। ते यथा सूर्यः सोमो महीपुत्रः सोमपुत्रो बृहस्पतिः शुक्रः शनैश्चरो राहुः केतुश्चेति ग्रहाः स्मृताः इति। तेषां स्वरूपाणि एवं भवति यत् सूर्यः पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वः सप्तरज्जुश्च द्विभुजः स्यात् सदा रविः। चन्द्रः श्वेतः श्वेताम्बरधरो दशाश्वः श्वेतभूषणः गदापाणिर्द्विबाहुश्च कर्तव्यो वरदः शशि। भौमः रक्तमाल्याम्बरधरः शक्तिशूलगदाधरः चतुर्भुजो मेषगमो वरदः स्याद्धरासुतः। बुधः पीतमाल्याम्बरधरः कर्णिकारसमद्युतिः खड्गचर्मगदापाणिः सिंहस्थो वरदो बुधः। गुरुशुक्रौ देवदैत्य गुरु तद्वत् पीतश्वेतौ चतुर्भुजौ दण्डिनौ वरदौ कार्यौ साक्ष्यसूत्रकमण्डलौ शनि
इंद्रनीलद्युतिः शूली वरदो गृध्रवाहनः वाणवाणासनधरः कर्तव्योऽर्कसुतः सदा। राहुः करालवदनः खड्गचर्मशूलीवरप्रदः नीलैः सिंहासनरथश्च राहुरत्र प्रशस्यते। केतुः धूम्राद्विबाहवः सर्वे गदिनो विकृतानना गृध्रासनगता नित्यं केतवः स्युर्वरप्रदः इति। सूर्यादीनां ग्रहाणां मूर्तिनिर्णयः। सूर्यादीनां ग्रहाणां मूर्तयः यथाक्रमेण ताम्र, स्फटिक, रक्तचन्दन, सुवर्ण, रौप्य, अयस्, शिशक, कांस्यैश्च निर्मातव्याः भवन्ति। पुनश्च यस्य ग्रहस्य यद्वर्णं तद्वर्णविशिष्टेन वस्त्रेण तद्वर्णविशिष्टं चित्रं च विलिख्य अथवा मण्डलोपरि रक्तचन्दनादिभिः ग्रहाणां चित्राङ्कनं कृत्वा ततः परं ग्रहवर्णानुसारं वस्त्रपुष्पादीनि समर्पयेत्। ग्रहाणां पूजाविधिः। ग्रहेभ्यः स्ववर्णानुसारं वासांसि कुसुमानि च समर्प्य चन्दन, बलि, धूप, गुग्गुल प्रभृतिभिः तेषाम् अर्चनं कृत्वा तत्तद्देवतानुसारं मन्त्रैः चरुं निर्माय निर्वपनं च कुर्यात्। सूर्यस्य कृते आकृष्णेन रजसा इत्यनेन मन्त्रेण इमं देवाः इत्यनेन मन्त्रेण सोमस्य कृते अग्निमूर्धादिवः ककुत् इत्यनेन मन्त्रेण मंगलस्य कृते उद्बुद्ध्यस्त्वाग्नेः इत्यनेन बुधस्य कृते बृहस्पते अतीयदर्य इत्यनेन बृहस्पतेः कृते अन्नात् परिश्रुत इत्यनेन शुक्रस्य कृते शन्नो देवी इत्यनेन शनेः कृते काण्डात् इत्यनेन राहोः कृते केतुं कृण्वन् इत्यनेन च केतुः कृते मन्त्रान् पठित्वा नवग्रहान् पूजयेत्। नवग्रहाणां समिध्यपि निर्दिष्टानि सन्ति। तानि यथा अर्कः, पलाशखदिर, अपामार्गो अथ पिप्पलः, उदुम्बरः, शमी, दुर्वा, कुशाश्च समिधः क्रमात् इति। अर्थात अर्क, पलाश, खदीर, अपामार्ग, अश्वत्थ, उदुम्बर, शमी, दुर्वा, कुशाश्च यथाक्रमेण सूर्यादि नवग्रहाणां समिधो भवन्ति। ग्रहशान्तये ब्राह्मण भोजनानि। कस्यापि पूजायाः साफल्यं ब्राह्मण भोजनेन भवति इति अस्माकं भारतीय धार्मिक परंपरायां विचारो वर्तते। अत्र ग्रहशान्त्यनन्तरं श्रुताध्ययन संपन्नान् ब्राह्मणान् आहूय आदित्यादि नवग्रहाणां कृते विधिपूर्वकं गुडौदनं, पायसं, हविष्यं, क्षीरसाष्टिकं, दध्योदनं, हविश्चूर्णं, भक्ष्यं, मांसं, चित्रान्नं च भोजनाय दद्यात्। तत्र भोजने उपर्युक्तानि भोजनानि सूर्यादिक्रमेण तत्स्थाने उद्दिष्टेभ्यः ब्राह्मणेभ्यः यथाक्रमं दद्यात्। अनन्तरं यथाशक्तिम् एतेषां ब्राह्मणानां सत्कारम् अपि कुर्यात्। ग्रहशान्तये ब्राह्मणेभ्यः दक्षिणा। ब्राह्मणानां कृते भोजन सत्काराद्यनन्तरं तेभ्यः दक्षिणामपि दद्यात्। तत्र सूर्यस्य कृते धेनुं दद्यात्, सोमस्य कृते शङ्खं, मंगलस्य कृते अनडवान्, बुधस्य कृते सुवर्णं, बृहस्पतेः कृते पीतवस्त्रं, शुक्रस्य कृते पाण्डुरवर्णयुक्तम् अश्वं, शनेः कृते कृष्णा गौ, राहुः कृते लौहशस्त्रं, केतुः कृते च
अजाम दक्षिणारूपेण दद्यात्। सर्वापि एतानि दक्षिणद्रव्याणि शक्त्यनुसारमेव भवितव्यानि। शान्तिकामस्य विशेषपूजा। वस्तुतः उपर्युक्तेषु विचारेषु यद्यपि अस्माभिः सर्वेषामेव ग्रहाणां शान्तिकर्माणि विविक्तानि, तथापि यस्य यः ग्रहः प्रतिकूलो भवति सः तमेव ग्रहं पूजयेत्। कारणं यत् ब्राह्मणः तेभ्यः एव ग्रहेभ्यः वरप्राप्ताः भवन्ति येषां पूजनेन खलु यजमानः सुखी भवति। ग्रहाधीनः नरेन्द्रः। ग्रहा एव सांसारिक स्थितिप्रलयस्य उत्थानपतनस्य च कारणभूताः भवन्ति। न केवलं साधारणमनुष्याणाम् अपि च राज्ञामपि उत्थानपतनस्य एते कारणभूताः भवन्ति। अतः ग्रहाः सर्वे पूज्याः। यः व्यक्तिः संवत्सरे न्यूनतया एकवारं पूर्वोक्त विधिना ग्रहान् पूजयति सः आरोग्य वरयुक्तश्च भूत्वा शतवर्षाणि जीवति। विषय संग्रहः। अस्मिन् पाठे द्वयोः प्रकरणयोः विघ्नस्य कारकहेतवः ज्ञापकहेतवश्च प्रतिपाद्य विघ्नानां प्रत्यक्षलिङ्गानि प्रतिपादितानि। विघ्न शान्त्यर्थम् आवश्यकं कर्मविधानं निर्णीय विनायकाभिभूतस्य लोकस्य कृते विनायकस्नपन विधिः, विनायक पूजोपस्थापन मंत्राश्च उपपादिताः सन्ति। वस्तुतः विनायक एव सर्वविघ्नानां विनाशकः। विघ्नोपशान्तये विनायकस्य पूजा अवश्यमेव कार्या। विनायकेन सह यदि मातुः अंबिकायाः पूजा भवेत् ततश्च ग्रहाणां शान्तिः विधीयते तर्हि शुभफलप्राप्तये अभीष्टसिद्धये च लोकः विघ्न विनाशकस्य पूजया सह ग्रहाणाम् अपि शान्तिं कुर्वन्ति। तदर्थमेव ग्रहशान्तेरपि सम्यक् विचारो अत्र कृतो वर्तते। ग्रहशान्तेः फलान्तराणि आदौ निर्णीतानि सन्ति। ग्रहाणां नामानि मूर्तिनिर्माणे च तेषां के धातवः उपयुज्यन्ते इति विचार्य ग्रहपूजाविधिश्च अत्र वर्णितो अस्ति। ग्रहपूजाविधौ ग्रहाणां मंत्र समित भोजन दक्षिण प्रभृतयश्च सम्यक् निर्दिष्टाः वर्तन्ते। शान्तिकामस्य लोकस्य विशेषग्रहपूजां विख्याप्य वस्तुतः ग्रहाधीना एव नरेन्द्राः सृष्टेः स्थितिकारणस्य च हेतुभूताः एव ग्रहाः इति सम्यक् वर्णितः। धन्यवादः।